श्रीमद्वाल्मीकि रामायणम् आरण्यकाण्डम् 170तमः सर्गः। पुरा राम महाबाहो महाबलपराक्रमं रूपमासीत् मम अचिन्त्यं त्रिषु लोकेषु विश्रुतं यथा सूर्यस्य सोमस्य शक्रस्य च यथा वपुः सो अहं रूपम् इदं कृत्वा लोकवित्रांसनं महत् ऋषीन् वनगतान् राम त्रासयामि ततस्ततः स्थूलशिरा नाम महर्षिः कोपितः मया स विचिन्वन् विविधं वन्यं रूपेण अनेन दर्शितः तेन अहं मुक्तः प्रेक्ष्य एवं घोरशाप अभिदायिना एतदेवं नृशंसं ते रूपमस्तु विगर्हितं स मया याचितः क्रुद्धः शापस्य अन्तः भवेत् इति अभिशापकृतस्य इति तेन इदं भाषितं वचः यदा चित्वा भुजौ रामः त्वां दहेत् विजने वने तदा त्वं प्राप्स्यसे रूपं त्वमेव विपुलं शुभं श्रिया विराजितं पुत्रं तेन धनोः त्वं विद्धि लक्ष्मण इन्द्रकोपात् इदं रूपं प्राप्तम् एवं रणाजिरे अहं हि तपसा उग्रेण पितामहम् अतोषयं दीर्घमायुः समे प्रादात् ततो मां विभ्रमः अस्पृशत् दीर्घमायुः मया प्राप्तं किं मां शक्रः करिष्यति इत्येवं बुद्धिम् आस्थाय रणे शक्रम् अदर्शयं तस्य बाहुप्रमुक्तेन वज्रेण शतपर्वणा शक्तिनी च शिरश्चैव शरीरे सम्प्रवेशितं स मया याच्यमानः सन् न अनयत् यमसाधनं पितामहवचः सत्यं तद् अस्तु इति मम अब्रवीत् अनाहारः कथं शक्तः भग्नशक्तिशिरोमुखः वज्रेण अभिहतः कालं सुदीर्घमपि जीवितुं स एव मुक्तः शक्रः मे बाहुयोजनम् आयतौ तदा च आस्यं च मे कुक्षौ तीक्ष्णदंष्ट्रम् अकल्पयत् सो अहं भुजाभ्यां दीर्घाभ्यां संक्षिप्य अस्मिन् वने चरन् सिंहद्वीपे मृगव्याघ्रान् भक्षयामि समन्ततः स तु माम् अब्रवीत् इन्द्रः यदा रामः स लक्ष्मणः चेत्स्यते समरे बाहु तदा स्वर्गं गमिष्यसि अनेन वपुषा तात वने अस्मिन् राजसत्तम यद्यत् पश्यामि सर्वस्य ग्रहणं साधुरोचये अवश्यं ग्रहणं रामः मन्ये अहं समुपैष्यति इमां बुद्धिं पुरस्कृत्य देहन्यासकृतश्रमः स त्वं रामो असि भद्रं ते न अहम् अन्येन राघव शक्यः हन्तुं यथा तत्त्वम् एवमुक्तं महर्षिणा अहं हि मतिसाचिव्यं करिष्यामि नरर्षभ मित्रं चैव उपदेक्ष्यामि युवाभ्यां संस्कृतो अग्निना एवमुक्तः तु धर्मात्मा धनुना तेन राघवः इदं जगाद वचनं लक्ष्मणस्य च पश्यतः रावणेन हृता भार्या सीता मम यशस्विनी निष्क्रान्तस्य जनस्थानात् सह भ्रात्रा यथा सुखं नाममात्रं तु जानामि न रूपं तस्य रक्षसः निवासं वा प्रभावं वा वदं भयं तस्य न विद्महे शोकार्तानाम् अनाथानाम् एवं विपरिदावतां कारुण्यं सदृशं कर्तुम् उपकारेण वर्ततां काष्ठानि आनीय भग्नानि काले शुष्कानि कुञ्जरैः दक्ष्यामः त्वां वयं वीरशौब्रे महति कल्पिते स त्वं सीतां समाचक्ष्व येन वा यत्र वा हृता कुरु कल्याणम् अत्यर्थं यदि जानासि तत्त्वतः एवमुक्तः तु रामेण वाक्यं धनुः अनुत्तमं प्रोवाच कुशलः वक्ता वक्तारमपि राघवं दिव्यमस्ति न मे ज्ञानं न अभिजानामि मैथिली यस्यां वक्ष्यति तं वक्ष्ये दग्धः स्वं रूपमास्थितः यो अभिजानाति तद्रक्षः तद्वक्ष्ये राम तत्परम् अदग्धस्य हि विज्ञातुं शक्तिः अस्ति न मे प्रभो राक्षसं तो महावीर्यं सीता येन हृता तव विज्ञानं हि महद्भ्रष्टं शापदोषेण राघव स्वकृतेन मया प्राप्तं रूपं लोकविगर्हितं किन्तु यावत् न याति अस्थं सविता श्रान्तवाहनः तावत् मां वटे क्षिप्त्वा दह राम यथाविधि दग्धः त्वया अहम् अवटे न्यायेन रघुनन्दन वक्ष्यामि तं महावीर यस्तं वेत्स्यति राक्षसं
तेन सख्यं च कर्तव्यं न्यायवृत्तेन राघव कल्पयिष्यति ते वीर साहाय्यं लघुविक्रम न हि तस्य अस्ति अविज्ञातं त्रिषु लोकेषु राघव सर्वान् परिवृतः लोकान् पुरा वै कारणान्तरे। इत्याशे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 170तमः सर्गः। सर्वं जगदम्बार्पणमस्तु। 270तमः सर्गः। एवमुक्तौ तु तौ वीरौ कबन्धेन नरेश्वरौ गिरिप्रदरमासाद्य पावकं विससर्जतुः लक्ष्मणस्तु महा उल्काभिः ज्वलताभिः समन्ततः चिताम् आदीपयामास सा प्रज्ज्वाल सर्वतः तच्छरीरं कबन्धस्य घृतपिण्डोपमं महत् मेधसा पच्यमानस्य मन्दं दगतपावकः स विधूय चिताम् आशु विधूमः अग्निरिव उत्थितः अरजे वाससि बिभ्रन्माल्यं दिव्यं महाबलः ततश्चितायाः वेगेन भास्वरः विरज अम्बरः उत्पपात आशु संहृष्टः सर्वप्रत्यङ्गभूषणः प्रभया च महातेजा दिशो दश विराजयन् सः अन्तरिक्षगतः वाक्यं कबन्धः रामम् अब्रवीत् शृणु राघव तत्त्वेन यथा सीताम् अवाप्स्यसि राम षड्युक्तयः लोके याभिः सर्वं विमृश्यते परिमृष्टः दशा अन्तेन दशा अभागेन सेव्यते दशा अभागगतः हीनः त्वं हि रामलक्ष्मणः यत्कृते व्यसनं प्राप्तं त्वया दारप्रदर्शनं तद् अवश्यं त्वया कार्यं स सुहृदाम्बर अकृत्वा न गीते सिद्धिम् अहं पश्यामि चिन्तयन् श्रूयतां राम वक्ष्यामि सुग्रीवः नाम वानरः भ्रात्रा निरस्तः क्रुद्धेन वालिना शक्रसूनुना ऋष्यमूके गिरिवरे पंपा पर्यन्तशोभिते निवसति आत्मवान् वीरः चतुर्भिः सह वानरैः वानरेन्द्रः महावीर्यः तेजोवान् अमितप्रभः सत्यसन्धः विनीतश्च धृतिमान् मतिमान् मह्यमहान् दक्षः प्रगल्भः द्युतिमान् महाबलपराक्रमः भ्रात्रा विवासितः वीर राज्यहेतोः महात्मना स ते सहायः मित्रं च सीतायाः परिमार्गणे भविष्यति हि ते राम मा च शोके मनकृथा भवितव्यं हि तच्चापि न तच्छक्यम् इह अन्यथा कर्तुम् इक्ष्वाकुशार्दूल कालो हि दुरतिक्रमः गच्छ शीघ्रम् इतो वीर सुग्रीवं तं महाबलं वयस्यं तं कुरु क्षिप्रम् इतो गत्वा अद्य राघव अद्रोहाय समागम्य दीप्यमाने विभावसौ न च ते सह अवमन्तव्यः सुग्रीवः वानराधिपः कृतज्ञः कामरूपी च सहाय अर्थी च वीर्यवान् शक्तौ हि अद्य युवां कर्तुं कार्यं तस्य चिकीर्षितम् कृतार्थः वा अकृतार्थः वा तव कृत्यं करिष्यति स ऋक्षरजसः पुत्रः पंपाम् अटति शङ्कितः भास्करस्य उरसः पुत्रः वालिना कृतकिल्बिषः सन्निधाय आयुधं क्षिप्रं ऋष्यमूख आलयं कपिं कुरु राघव सत्येन वयस्यं मनचारिणं सहि स्थानानि कार्ष्ण्येन सर्वाणि कपिकुञ्जरः नरमांस अशिनां लोके नैपुण्यात् अधिगच्छति न तस्य अविदितं लोके किञ्चिदस्ति हि राघव यावत् सूर्यः प्रतपति सहस्रांशुः परन्तपः स नदी विपुलान् शैलान् गिरिदुर्गाणि कन्दरान् अन्विष्य वानरैः सार्धं पत्नीं ते अभिगमिष्यति वानरांश्च महाकायान् प्रेषयिष्यति राघव दिशो विचेतुं तां सीतां त्वद्वियोगेन शोचति अन्वेष्यति वरारोहां मैथिलीं रावणालये स मेरुशृङ्ग अग्रगताम् अनिन्दितां प्रविश्य पातालतले अपि वा आश्रितां प्लवङ्गमानं ऋषभः तव प्रियां निहत्य रक्षांसि पुनः प्रदास्यति। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 270तमः सर्गः। सीतारामाभ्यां नमः। 370तमः सर्गः। दर्शयित्वा तु रामाय सीतायाः परिमार्गणे वाक्यम् अर्थज्ञः कबन्धः पुनरब्रवीत् एष राम शिवः पन्था यत्र एते
पुष्पिता द्रुमाः प्रतीचीं दिशमाश्रित्य प्रकाशन्ते मनोरमाः जाम्बूप्रियाळपनसान्यग्रोध प्लक्षतिन्दुकाः अश्वत्थाः कर्णिकाराश्च चूताश्च अन्ये च पादपाः धन्वना नागवृक्षाश्च तिलका नक्तमालकाः नील अशोकाः कदम्बाश्च करवीराश्च पुष्पिताः अग्निमुख्या अशोकाश्च सुरक्ताः पारिभद्रकाः तान् आरुह्य अथवा भूमौ पातयित्वा च तान् बलात् फलानि अमृतकल्पानि भक्षयित्वा गमिष्यतः तद् अतिक्रम्य काकुत्स्थवनं पुष्पितपादपं नन्दनप्रतिमं तु अन्यत् कुरवः तु उत्तरा इव सर्वकालफला यत्र पादपाः मधुरस्रवाः सर्वे च ऋतवः तत्र वने चैत्ररते यथा फलभारनथाः तत्र महाविटपदारिणः शोभन्ते सर्वतः तत्र मेघपर्वतसन्निभाः तान् आरुह्य अथवा भूमौ पातयित्वा अथवा सुखं फलानि अमृतकल्पानि लक्ष्मणः ते प्रदास्यति चङ्क्रमन्तौ वरान् शैलात् शैलं वनात्वनं ततः पुष्करिणीं वीरौ पम्पां नाम गमिष्यतः अशर्खराम् अविभ्रंशां समतीर्थाम् अशैवलां रामसञ्जातवालुकां कमल उत्पलशोभितां तत्र हंसाः प्लवहाः क्रौञ्चाः कुरराश्चैव राघव वल्गुस्वराः निकूजन्ति पम्पासलिलगोचराः न उद्विजन्ते नरान् दृष्ट्वा वदस्य अकोविदाः शुभाः पिण्ड उपमान् स्थूलां स्थान् द्विजान् भक्षयिष्यतः रोहितान् वक्रतुण्डांश्च नलमीनांश्च राघव पम्पायाम् इषुभिः मत्स्यान् तत्र रामवरान् हतान् निस्त्वक्पक्षान् अयस्तप्तान् अकृशान एककण्टकान् तव भक्त्या समायुक्तः लक्ष्मणः सम्प्रदास्यति वृषं तान् खादितः मत्स्यान् पम्पायाः पुष्पसञ्चये पद्मगन्धि शिवं वारि शुक शीतम् अनामयम् उद्धृत्य स तदा अक्लिष्टं रूप्य स्फाटिकसन्निभम् अथ पुष्करपर्णेन लक्ष्मणः पाययिष्यति स्थूलान् गिरिगुहाशय्यान् वानरान् वनचारिणः सायान् हे विचरन् राम दर्शयिष्यति लक्ष्मणः अपां लोभात् उपावृत्तान् वृषभानिव नर्दतः स्थूलान् पीतांश्च पम्पायां द्रक्ष्यसि त्वं नरोत्तम सायान् हे विचरन् राम विटपि माल्यधारिणः शिव उदकं च पम्पायां दृष्ट्वा शोकं विहास्यसि सुमनोभिः चिताः तत्र तिलका नक्तमालकाः उत्पलानि च पुल्लानि पङ्कजानि च राघव न तानि कश्चित् माल्यानि तत्र आरोपिता नरः न च वै म्लानतां यान्ति न च शीर्यन्ति राघव मतङ्गशिष्याः तत्र आसन् ऋषयः सुसमाहिताः तेषां भार अभितप्तानां वन्यम् आहरतां गुरोः ये प्रपेतुः महीं तूर्णं शरीरात् स्वेदबिन्दवः तानि माल्यानि जातानि मुनीनां तपसा तदा स्वेदबिन्दुसमुत्थानि न विनश्यन्ति राघव तेषां गतानाम् अद्यापि दृश्यते परिचारिणी श्रमणी शबरी नाम काकुत्स्थ चिरजीविनी त्वां तु धर्मे स्थिता नित्यं सर्वभूत नमस्कृतं दृष्ट्वा देव उपमं राम स्वर्गलोकं गमिष्यति ततः तद् राम पम्पायाः तीरमाश्रित्य पश्चिमम् आश्रमम् आस्थानम् अतुलं गुह्यं काकुत्स्थ पश्यसि न तत्र आक्रमितुं नागाः शक्नुवन्ति तद् आश्रमे ऋषेः तस्य मतङ्गस्य विधानात् तच्च काननं मतङ्गवनम् इत्येव विश्रुतं रघुनन्दन तस्मिन् नन्दनसङ्काशे देव अरण्य उपमे वने नानाविहगसङ्कीर्णे रम्स्यसे राम निर्वृतः ऋष्यमूकः तु पम्पायाः पुरस्तात् पुष्पितद्रुमः सुदुःख आरोहणश्चैव शिशुनाग अभिरक्षितः उदारः ब्रह्मणा चैव पूर्वकाले अभिनिर्मितः शयानः पुरुषः राम तस्य शैलस्य मूर्धनि यत् स्वप्नं लभते वित्तं तत् प्रबुद्धः अधिगच्छति यस्तु येनं विषम आचारः पापकर्म रोहति
तत्रैव प्रहरन्ति येनं सुप्तम् आदाय राक्षसाः। तत्रापि शिशुनागा नाम आक्रन्दः श्रूयते महान्। क्रीडतां राम पम्पायां मतङ्ग आश्रमवासिनां सक्ताः रुधिरधाराभिः संहत्य परमद्विपाः प्रचरन्ति पृथक्कीर्णाः मेघवर्णाः तरस्विनः। ते तत्र पीत्वा पानीयं विमलं चारुशोभनम् अत्यन्तसुखसंस्पर्शं सर्वगन्धसमन्वितं निर्वृत्ताः संविगाहन्ते वनानि वनगोचराः वृक्षांश्च दीपिनश्चैव नीलकोमलप्रभान् रुरून् अपेतान् अजयान् दृष्ट्वा शोकं प्रहास्यसि। राम तस्य तु शैलस्य महती शोभते गुहा शिलापिदाना काकुस्थ दुःखं च अस्याः प्रवेशनं। तस्या गुहायाः प्राग्द्वारे महान् शीत उदकः ह्रदः बहुमूलफलः रम्यः नाना नगसमाकुलः। तस्यां वसति धर्मात्मा सुग्रीवः सह वानरैः। कदाचित् शिखरे तस्य पर्वतस्यापि तिष्ठति। कबन्धः तु अनुशास्य एवं तौ उभौ रामलक्ष्मणौ स्रग्वी भास्करवर्णाभः के व्यरोचत वीर्यवान् तं तु कस्थं महाभागं तौ उभौ रामलक्ष्मणौ प्रस्थितौ त्वं व्रजस्व इति वाक्यम् ऊचतुः अन्तिके। गम्यतां कार्यसिद्ध्यर्थम् इति तौ अब्रवीत् स च सुप्रीतौ तौ अनुज्ञाप्य कबन्धः प्रस्थितः तदा स तत्कबन्धः प्रतिपद्य रूपं मृतः श्रिया भास्वर सर्वदेहः निदर्शयन् रामम् अवेक्ष्य कस्तः सख्यं कुरुष्व इति तदा अभ्युवाच। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 3सप्ततितमः सर्गः। सीतारामाभ्यां नमः। चतुस्सप्ततितमः सर्गः। तौ कबन्धेन तं मार्गं पम्पायाः दर्शितं वने ततस्तुः दिशं गृह्य प्रतीचीं नृपरात्मजौ तौ शैलेषु आचित अनेकान् क्षौद्रपुष्पफलद्रुमान् वीक्षन्तौ जग्मतुः द्रष्टुं सुग्रीवं रामलक्ष्मणौ कृत्वा तु शैलपृष्ठे तु तौ वासं रघुनन्दनौ पम्पायाः पश्चिमं तीरं राघवौ उपतस्ततुः तौ पुष्करिण्याः पम्पायाः तीरमासाद्य पश्चिमम् अपश्यतां ततस्तत्र शबर्याः रम्यमाश्रमं तौ तम् आश्रमम् आसाद्य द्रुमैः बहुभिः आवृतं सुरम्यम् अभिवीक्षन्तौ शबरीम् अभ्युपेयतुः तौ दृष्ट्वा तु तदा सिद्धाः समुत्थाय कृत अञ्जलिः पादौ जग्राह रामस्य लक्ष्मणस्य च धीमतः पाद्यम् आचमनीयं च सर्वं प्रादात् यथाविधि तामुवाच ततो रामः श्रमणीं धर्मसंस्थिता कच्चित्ते निर्जिता विघ्नाः कच्चित्ते वर्धते तपः कच्चित्ते नियतः कोपः आहारश्च तपोदने कच्चित्ते नियमाः प्राप्ताः कच्चित्ते मनसः सुखं कच्चित्ते गुरुशुश्रूषा सफला शारुभाषिणी रामेण तापसी पृष्टा सा सिद्धा सिद्धसम्मता शशंस शबरी वृद्धा रामाय प्रत्यवस्थिता अद्य प्राप्ता सिद्धिः तव सन्दर्शनात्मया अद्य मे सफलं जन्म गुरवश्च सुपूजिताः अद्य मे सफलं तप्तं स्वर्गश्चैव भविष्यति त्वयि देववरे राम पूजिते पुरुषर्षभ तव अहं चक्षुषा सौम्य पूता सौम्येन मानद गमिष्यामि अक्षयान् लोकान् त्वत्प्रसादात् अरिन्दम चित्रकूटं त्वयि प्राप्ते विमानैः अतुलप्रभैः इतस्ते दिवमारूढा यान् अहं पर्यचारिषं तैश्च अहमुक्ता धर्मज्ञैः महाभागैः महर्षिभिः आगमिष्यति ते रामः सुपुण्यम् इमम् आश्रमं स ते प्रतिगृहीतव्यः सौमित्री सहितः अतिथिः तं च दृष्ट्वा वरान् लोकान् अक्षयान् त्वं गमिष्यसि एवमुक्ता महाभागैः तदा अहं पुरुषर्षभ मया तु सञ्चितं वन्यं विविधं पुरुषर्षभ तव अर्थे पुरुषव्याघ्र पम्पायाः तीरसम्भवम् एवमुक्तः स धर्मात्मा शबर्या शबरीम् इदं राघवः प्राहविज्ञाने तां नित्यम् अबहिष्कृतां धनोः सकाशात् तत्त्वेन प्रभावं ते महात्मनां श्रुतं प्रत्यक्षम् इच्छामि संद्रष्टुं यदि मन्यसे एतत्तु वचनं श्रुत्वा रामवक्त्रविनिसृतं शबरी दर्शयामास तौ उभौ तद्वनं महत् पश्य मेघगणप्रख्यं मृगपक्षिसमाकुलं मतङ्गवनम् इत्येव विश्रुतं रघुनन्दन इह ते भवितात्मानः गुरवः मे महाद्युते जुहुवान् चक्रिरे नीडं मंत्रवत् मंत्रपूजितम् इयं प्रत्यक्स्थली वेदी यत्र ते मे सुसत्कृताः पुष्प उपहारं कुर्वन्ति श्रमात्
उद्वेपिभिः करैः तेषां तपप्रभावेण पश्य अद्यापि रघुत्तम द्योतयन्ति दिशः सर्वाः श्रिया वेदि अतुलप्रभा अशक्नुवद्भिः तैः गन्तुम् उपवासश्रम आलसैः चिन्तितेन आगतान् पश्य समेतान् सप्तसागरान् कृत अभिषेकैः तैः न्यस्था वल्कलाः पादपेषु इह अद्यापि न विशुष्यन्ति प्रदेशे रघुनन्दन देवकार्याणि कुर्वद्भिः यानि इमानि कृतानि वै पुष्पैः कुवलयैः सार्धं म्लानत्वं न तु यान्ति वै कृत्स्रं वनम् इदं दृष्टं श्रोतव्यं च श्रुतं त्वया तदिच्छामि अभ्यनुज्ञाता त्यक्ष्यामि एतत् कलेवरं तेषाम् इच्छामि अहं गन्तुं समीपं भावितात्मनां मुनीनामाश्रमः येषामहं च परिचारिणी धर्मिष्ठं तु वच श्रुत्वा राघवः सह लक्ष्मणः प्रहर्षम् अतुलं लेभे आश्चर्यम् इति च अब्रवीत् ताम् उवाच ततो रामः शबरीं संशितव्रताम् अर्चितो अहं त्वया भद्रे गच्छ कामं यथा सुखम् इत्येव मुक्ता जटिला चीरकृष्णा अजिन अम्बरा अनुज्ञाता तु रामेण कुत्वा आत्मानं हुताशने ज्वलत्पावकसङ्काशा स्वर्गमेव जगामः दिव्य आभरणसंयुक्ता दिव्यमाल्यानुलेपना दिव्य अम्बरधरा तत्र बभूव प्रियदर्शना विराजयन्ती तं देशं विद्युत्सौदामिनी यथा यत्र ते सुकृतात्मानः विहरन्ति महर्षयः तत्पुण्यं शबरीस्थानं जगाम आत्मसमाधिना इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे चतुस्सप्ततितमः सर्गः सीतारामाभ्यां नमः पञ्चसप्ततितमः सर्गः दिवं तु तस्यां यातायां शबर्यां स्वेन तेजसा लक्ष्मणेन सह भ्रात्रा चिन्तयामास राघवः चिन्तयित्वा तु धर्मात्मा प्रभावं तं महात्मनां हितकारिणम् एकाग्रं लक्ष्मणं राघवः अब्रवीत् दृष्टो मया आश्रमः सौम्य बहु आश्चर्यः कृतात्मना विश्वस्तमृगशार्दूलः नानाविहगसेवितः सप्तानां च समुद्राणां तेषां तीर्थेषु लक्ष्मण उपसृष्टं च विधिवत् पितरश्चापि तर्पिताः प्रणष्टम् अशुभं यत् नः कल्याणं समुपस्थितं तेन तु एतत् प्राहृष्टं मे मनो लक्ष्मणसम्प्रति हृदये मे नरव्याघ्र शुभम् आविर्भविष्यति तदा गमिष्यावः पंपां तां प्रियदर्शनां ऋष्यमूकः गिरिः यत्र न अतिदूरे प्रकाशते यस्मिन् वसति धर्मात्मा सुग्रीवः अंशुमतः सुतः नित्यं वालिभयात् त्रस्तः चतुर्भिः सह वानरैः अहं त्वरे च तं द्रष्टुं सुग्रीवं वानरर्षभं तद् अधीनं हि मे कार्यं सीतायाः परिमार्गणम् इति ब्रुवाणं तं वीरं सौमित्रिः इदमब्रवीत् गच्छावः त्वरितं तत्र ममापि त्वरते मनः आश्रमात् ततस्तस्मात् निष्क्रम्य स विशाम्पतिः आजगाम ततः पंपां लक्ष्मणेन सह प्रभुः समीक्षमाणः पुष्पाढ्यं सर्वतो विपुलद्रुमं कोयष्ठीभिः च अर्जुनकैः शतपत्रैश्च कीरकैः एतैश्च अन्यैश्च बहुभिः नादितं तद्वनं महत् स रामः विविधान् वृक्षान् सरांसि विविधानि च पश्यन् काम अभिसन्तप्तः जगाम परमं हृदं स तामासाद्य वै रामः दूरात् पानीयवाहिनी मतङ्गसरसं नाम हृदं सम् अवगाहत तत्र जग्मधुः अव्यग्रौ राघवौ समाहितौ स तु शोकसमाविष्टः रामः दशरथात्मजः विवेश नलिनीं रम्यां पङ्कजैश्च समावृतां तिलक अशोक पुन्नाग बकुल उद्दाळ काशिनीं रम्य उपवन संवादां पद्मसंपीडित उदकां स्फटिक उपमतोयां तां श्लक्ष्णवालुकसन्ततां मत्स्यकच्छपसंवादां तीरस्थ द्रुमशोभितां सखीभिः इव संयुक्तां लताभिः अनुवेष्टितां किन्नर उरग गन्धर्व यक्षराक्षससेवितां नानादुर्मलतां कीर्णां शीतवारी निधिं शुभां पद्मसौगन्धिकैः ताम्रां शुक्लां कुमुदं मण्डलैः नीलां कुवलये उद्घाटैः बहुवर्णां कुतामिव अरविन्द उत्पलवतीं पद्मसौगन्धिकायुधां पुष्पित आम्रवर्ण उपेतां
बर्हिणः उद्गुष्ठनादितां सा तां दृष्ट्वा ततः पम्पां रामः सौमित्रिणा सह विललाप च तेजस्वी रामः दशरथात्मजः तिलकैः बीजपूरैश्च वटैः शुक्लद्रुमैः तथा पुष्पितैः करवीरैश्च पुन्नागैश्च सुपुष्पितैः मालती कुन्दगुल्मैश्च भण्डीरैः निचुलैः तथा अशोकैः सप्तपर्णैश्च केतकैः अतिमुक्तकैः अन्यैश्च विविधैः वृक्षैः प्रमदाम् इव शोभिताम् अस्याः तीरे तु पूर्वोक्तः पर्वतः धातुमण्डितः ऋष्यमुख इति ख्यातः चित्रपुष्पितपादपः हरिः ऋक्षराजः नाम्नः पुत्रः तस्य महात्मनः अद्यास्ते तु महावीर्यः सुग्रीव इति विश्रुतः सुग्रीवम् अभिगच्छत्वं वानरेन्द्रं नरर्षभ इत्युवाच पुनर्वाक्यं लक्ष्मणं सत्यविक्रमः कथं मया विना सीतां शक्यं लक्ष्मणजीवितुम् इत्येवमुक्त्वा मदनाभिपीडितः स लक्ष्मणं वाक्यम् अनन्यचेतनः विवेशपम्पां नलिनी मनोरमां तम् उत्तमं शोकम् उदीरयाणः क्रमेण गत्वा प्रविलोकयन् वनं ददर्श पम्पां शुभदर्शकाननाम् अनेकनानाविधपक्षिसङ्कुलां विवेश रामः सकलक्ष्मणेन इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 75तमः सर्गः। अरण्यकाण्डं सम्पूर्णं। सीतारामाभ्यां नमः।